नक्तं बलिमिच्छन्तो विदधस्य प्रेष्याः तेभ्यो बलिं पुष्टिकामो हरामि मयि पुष्टिं पुष्टिपतिर्दधातु। भूतं स्थानमाश्रित्य तिष्ठति स्थानं त्यक्त्वा फलं तत् यत्रेष्टं तत्र गच्छतु। परमेश्वर्यै नमः। वेदोक्तमन्त्रैः कर्पूरमङ्गलनीराजनं दर्शयामि दिव्यरक्षां धारयामि। वतीपतये हर हर महादेव। दोस्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। साङ्गायै सायुधायै सवाहनायै सर्वालङ्कारभूषितायै श्रीचण्डिका दुर्गा परमेश्वर्यै नमः। वेदोक्तमन्त्रैः पुष्पाञ्जलिं समर्पयामि। ॐ याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगं हसः।